माय माऊली नमस्कार. श्री गणपती अथर्व शीर्षम अभिवाचन करत आहे. हरि ओम नमस्ते गणपतये. त्वमेव प्रत्यक्षं तत्त्वमसि. त्वमेव केवलं कर्तासि. त्वमेव केवलं धर्तासि. त्वमेव केवलं हर्तासि. त्वमेव सर्वं खल्विदं ब्रह्मासि. त्वं साक्षात् आत्मासि नित्यं ऋतं वच्मि सत्यं वच्मि. अवतं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानम् अवशिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोर्ध्वातात् अवधरातात् सर्वतो मां पाहि पाहि समन्तात्. त्वं वाङ्मयस्त्वं चिन्मयः. त्वम् आनन्दमयस्त्वं ब्रह्ममयः. त्वं सच्चिदानन्दादितयोऽसि. त्वं प्रत्यक्षं ब्रह्मासि. त्वं ज्ञानमयो विज्ञानमयोऽसि. सर्वं जगदीदं त्वत्तो जायते. सर्वं जगदीदं तत्त्वं तिष्ठति. सर्वं जगदीदं त्वयि लयमेष्यति. सर्वं जगदीदं त्वयि प्रत्येति. त्वं भूमिरापो निलो नलो निलो नभाः. त्वं भूमिरापो नलो निलो नभाः. त्वं चत्वारि वाक्पदानि. त्वं गुणत्रयातीतः. त्वं देहत्रयातीतः. त्वं कालत्रयातीतः. त्वं मूलाधारस्थितोऽसि नित्यं. त्वं शक्तित्रयात्मकाः. त्वं योगिनो ध्यायन्ति नित्यं. त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरं गणादिं पूर्वमुच्चार्य वर्णादि तदनन्तरम् अणुस्वारपरतराः अर्धेदुलसितं तारेण ऋतं. एतत्तवमनुस्वरूपं गकारपूर्णरूपम् अकारो मध्यमरूपम् अनुस्वारचान्त्यरूपम् बिन्दुरुत्तररूपम् नादसन्धानम् संहितासन्धिः शैषा गणेशविद्याः गणकरुषि नृच्छुत गायत्री छन्दः गणपतिर्देवतः. ॐ गं गणपते नमः. एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्. एकदन्तं चतुरस्तं पाशामकुशधारिणं रथं च वरदं हस्तैर्बिभ्राणं मुषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमूर्च्छितम् आविर्भूतं च सृष्टादौ प्रकृते पुरुषात् परम्. एवं ध्यायति यो नित्यं स योगी योगिनां वराः. नमो व्रात्पतये नमो गणपतये नमः. प्रथमपतये नमस्ते अस्तु. लम्बोदराय एकदन्ताय विघ्ननाशिनी शिवसूताय वरदमूर्ते नमः. एतत् अथर्वशीर्षं योदिते स ब्रह्मभूयाय कल्पते. स सर्वविज्ञानबाध्यते. स सर्वथा सुखमेधते. स पञ्चमा पापात् प्रमुच्यते. सायमधियानो दिवसकृतं पापं नाशयति. प्रातर्धियानो रात्रिकृतं पापं नाशयति. सायं प्रातः प्रजानो अपापो भवति. सर्वत्र धियानोपविघ्नो भवति. धर्मार्थ काममोक्षं च विन्दति. इदम् अथर्वशीर्षमशिष्याय न देयम्. यो यदि मोहाध्यास्यति स पापीयान् भवति. सहस्रवर्तनात् यं यं काममधीते तं तमनेन साधयेत्. अनेन गणपति अभिषिञ्चयति स वाग्भिर्भवति. चतुर्थ्या मह्नन् प्रचपति स विद्यावान् भवति. इत्यथर्ववाक्यम्. ब्रह्मध्यावरणं विद्यात् स विवेति कदाचनेति. यो दुर्वाङ्कुरयजति स वैश्रवणोपमो भवति. यो लाजैर्यजति स यशवान् भवति. स मेधवान् भवति. यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति. यः साज्यममीद
वीर यजति स सर्वं लभते अष्टो ब्राह्मणान् सम्यग्र ग्राहयित्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमासन्निनो वा जप्त्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते स सर्वविद् भवति स सर्वविद् भवति ये एवं वेद इत्युपनिषत्। ॐ भद्रं कर्णेभिः स्वस्तिः स्वहनावतु सनौ भुनक्तु सवीर्यं करवावहै तेजस्विनावधीमस्तु मां विदुषावहै। ओम शांति शांति शांति। बोला गणपती बाप्पा मोरया, बाप्पा बाप्पा मोरया, गणपती बाप्पा मोरया, बाप्पा बाप्पा मोरया।